रैट्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं श्रौत्रार्हन्ति च नैपुण्यमक्षिभिरार्दिवं तोष्कुल्यमानोऽप्यनुजयतीतरा। सर्वेभ्यः सुप्रभातम्। वयम् अद्यतनवर्गस्य आरम्भं कुर्मः। स्क्रीन् शेर् करिष्यामि। वयम् अस्मिन् प्रकरणे इजादेः सनुमः इति नियमं पश्यामः स्म। इजादेः सनुमः इति नियमसूत्रम् अस्ति। किमर्थं नियमसूत्रम् इति अहं वदामि। कारणं तत्र एवमस्ति, यदा प्रेङ्खणीयम् इत्यादि स्थानेषु क्षम्यतां, तत्र काचित् समस्या च। अस्तु, तर्हि कृत्यचः इति सूत्रेण इव वस्तुतः तत्र किं भवितुमर्हति? तत्र नकारस्य नत्वं भवितुमर्हति प्रेङ्खणीयम् इत्यत्र। कारणं तत्र उपसर्गे रेफः अस्ति, तदनन्तरं धातुः, तदनन्तरं कृत्प्रत्ययः, कृत्प्रत्यये नकारः, नकारः स्वरात् परमस्ति, तर्हि तत्र नकारस्य नत्वं भवति इति वयम् एतेन सूत्रेण वयं कृतवन्तः। वयं जानीमः केन? कृत्यचः इति सूत्रम्। उपसर्गस्तात् निमित्तात् परस्य अचः उत्तरस्य कृस्थस्य नस्य नत्वं स्यात् इति। तर्हि पुनः अनेन सूत्रेण विशेषतया किं क्रियते इति विषयः। तथा अहं ह्यः काश्चित् सूचनां दत्तवान् इदं नियमसूत्रम् इति। तत्र एकः विशिष्टनियमः अस्ति। सः कः? यदि धातु नुम् सहितमस्ति, अर्थात् धातौ नुम् इति आगमः यदि अस्ति, नुम् सहित धातुः अस्ति, तदेव सनुमः इति। तत्र विशेषः क्रियते। यदि धातुः नुम् सहितः अस्ति चेत् तत्र केवलम् इजादेः हलन्त धातोः एव परस्य नकारस्य कृत्प्रत्ययस्थस्य नकारस्य नत्वं भवति इति तत्र किं क्रियते? नियमः क्रियते। तदेव कृत्तस्थस्यैव इति तत्र उक्तम्। अर्थात् तत्र एकः कश्चन विशेषनियमः क्रियते। यदि धातुः नुम् सहितः अस्ति चेत्, सामान्य धातोः विषये कृत्यचः, सामान्य धातुः भवति चेत् कृत्यचः इति विवरणम्। परन्तु यदि धातु
नुम् सहितः भवति तर्हि तत्र कश्चन नियमः सर्वेषां नुम् सहित धातूनां धातोः सर्वेभ्यः नुम् सहित धातुभ्यः परस्य कृत् प्रत्ययस्तस्य नकारस्य णत्वं न भवति केवलम् इज आदि इचादि अनन्तरं हलन्त धातोः एव भवति अन्येषां धातूनां न भवति इति अस्मिन् तत्र किं क्रियते अत्र अत्र नियमः क्रियते अयं नियमः क्रियते अत्र एषः अत्र नियमः अर्थात् एतेन किं भवति इत्युक्ते तत्र अन्येषाम् अर्थात् एतद् विहाय एतद् लक्षणं विहाय अर्थात् इजाति हलन्त एतद् लक्षणं विहाय अन्येषां धातूनां विषये किं न भवति अर्थात् अन्येषां धातूनां विषये अयं नियमः न भवति इति अस्माभिः अवगन्तव्यं तदेकवारं ह्यः वक्तव्यमासीत् परन्तु अस्माकं समयः अग्रे गतः इति अहं ह्यः तत् न उक्तवान् तर्हि भवता एवं अस्तु तर्हि एवं एतत् मनसि निधाय वयम् अग्रे गच्छामः तर्हि एतस्य सूत्रस्य अर्थं पश्यामः सनुमः चेत् भवति तर्हि इजादेः हलन्तात् विहितः यः कृत् तस्थस्यैव प्रेङ्घणीयम् इति तस्य उदाहरणं प्रेङ्घणीयम् इति तस्य उदाहरणमपि उक्तं तत् तावत्पर्यन्तं वयं ह्यः कृतवन्तः एतत् ह्यस्तनविषयः ह्यस्तनविषयस्य केवलम् अहं पुनस्मारणं कृतवान् अद्य विषयः ह्यः अस्माभिः चर्चितः विषयः प्रेङ्घणीय परन्तु तत्र कश्चन नियमः अस्ति तस्य नियमस्य विवरणं कृतवान् अहं तर्हि अत्र स्पष्टम् इजादि अनन्तरं हलन्त धातु नुम् सहित धातु तस्य धातोः परस्य तस्मात् धातोः परस्य किं भवति कृत् प्रत्ययस्तस्य नकारस्य णत्वं भवति इति वयं दृष्टवन्तः तर्हि एतस्मिन् विषये वयम् एवं प्रेङ्घणीय इति उदाहरणम् अस्माभिः दृष्टं प्रेङ्घणीय इति उदाहरणं दृष्टं प्रेङ्घणीयम् इति भवति तत्र तदनन्तरं वयम् अग्रे गच्छामः तर्हि अत्र अस्मिन् सूत्रे तत्र किञ्चित् दलप्रयोजनं पदप्रयोजनम् अस्ति पदप्रयोजनं प्रतिपादयति पदप्रयोजनविषये वयं किञ्चित् पश्यामः तत्र एवमस्ति दलप्रयोजनम् अस्ति तत्र पश्यतु इजादेः किम् इति एकः प्रश्नः इजादेः किम् इति प्रश्नः अर्थात् अत्र सूत्रे इजादेः इति पदस्य का आवश्यकता इति प्रश्नः तस्य उत्तरम् आचार्यः वदति तदर्थम् आचार्यः अपरम् एकं धातुं दर्शयति पश्यतु सर्वेषां धातूनाम् अयं नियमः नास्ति इजादि धातूनाम् एव भवति तर्हि इच् भिन्न धातूनां प्रयोगे तथा न भवेत् इति कृत्वा पश्यतु उदाहरणं प्रत्युदाहरणं पश्यतु तत्र एक धातु अस्ति मगि धातु सर्पणे इत्यर्थे मगि धातु सर्पणार्थकः धातुः सर्पणार्थे मगि इति धातु सर्पणम् इत्युक्ते गत्यर्थक धातु अस्ति सर्पणं नाम एकया दृष्ट्या गत्यर्थक धातु अस्ति अर्थात् भवन्तः जानन्ति न जानन्ति चेदपि मङ्गति इति क्रियापदम् अस्ति तस्य किं क्रियापदं मङ्गति इति क्रियापदं मङ्गति इत्युक्ते गच्छति इत्यर्थः गत्यर्थक धातु अस्ति सर्पति सर्पति इति सर्पते इति वस्तुतः गच्छति इत्येव अर्थः गत्यर्थक धातु अस्ति यदा सर्पति इत्यस्मात् सर्पः इति शब्दः भवति खलु सर्पः इति सर्पति इति सर्पः अपसर्प इत्यादिकं वदति सर्प सर्प इत्यादिकं वदति इत्युक्ते भवन्तः प्रसिद्धां कथां श्रुतवन्तः स्युः तत्र यदा एतस्य कः अस्ति कस्यचित् कः नहुषः नहुषस्य कथां श्रुतवन्तः स्युः यदा सप्तर्षयः
स्वीकृत्य गच्छति तस्य रथः तस्य तदा सः वदति खलु सर्प सर्प इति वदति भवान् सर्पः भवतु इति शापं ददाति इत्यादिकं तर्हि एवं सर्प इति सर्पते इति मगि धातु अस्ति मगि धातु तत्र भुवादिगणे अस्ति परस्मैपद धातु मगि धातु परस्मैपद धातु अस्ति मगि गतौ इत्यर्थः अस्ति मगि गतौ वस्तुतः मगि इति धातु अस्ति चेदपि सः धातुः अहम् अत्यन्तं मन्दवेगेन वदन् अस्मि इतोपि मन्दं वक्तुं न शक्नोमि मगि धातु तस्य किमस्ति भवन्तः जानन्तु इदानीं मगि धातु अस्ति मगि धातोः इकारः इत् अस्ति मगि धातोः इकारः इत् अस्ति तेन किं भवति धातु अस्ति मागी अभवत् प्रातःकाले भवता मागी स्मरणं भवति मगी धातु मगी एकनिमेषः मगी इति ह्रस्वः अस्ति परन्तु सः धातुः किं भवति इकारः इत् भवति इकारः इत् भवति इति कृत्वा तत्र इदित् धातु अस्ति मगी धातु इदित् अस्ति मगि धातु इदित् अस्ति इति कृत्वा तत्र नुमागमः भवति तद् वयं ह्यः दृष्टवन्तः यः धातुः इकारः यदि इत् भवति अन्ते तर्हि तस्मात् धातोः नुम् इति आगमः भवति तर्हि नुम् इति आगमः भवति चेत् तत्र किं भवति नुमागमः भवति चेत् म अनन्तरं न अनन्तरं ग इति भवति नुमागमः भवति चेत् तदनन्तरं तत्रत्य नकारस्य तत्र यः नकारः भवति सः नकारः अनुस्वारः भवति अनुस्वारः एषा प्रक्रिया अस्ति सः मकारः मकारस्य तस्य मकारस्य अनुस्वारः भवति चेत् एवं भवति तत्र अनुस्वारः भवति अनुस्वारे सति मङ् इति भवति तदनन्तरं पुनः अङ् भवति मंग इति भवति एकनिमेषः दर्शयामि मंग इति भवति पश्यतु एवं भवति मंग इति भवति तदनन्तरं पुनः तस्य अनुस्वारस्य परसवर्णः भवति परसवर्णः भवति चेत् किं भवति म तदनन्तरम् अत्र पुनः परसवर्णः भवति चेत् किं भवति ङकारः भवति तदनन्तरं ग भवति तर्हि एवं धातुः भवति मंग इति अस्ति वस्तुतः एतद् भवन्तः नोट् कुर्वन्तु मंग मगि सर्पणे इति अस्ति मगि सर्पणे इत्यस्य प्रयोगसमये मंग इति दृश्यते तस्मात् मंगति इति रूपं भवति मंगति इति रूपं तर्हि मूलधातुः अस्ति मगि तस्मात् पुनः नुम् आगमस्य पुनः अनुस्वारः अनुस्वारस्य पुनः तत्र तत्र सवर्णः परसवर्णः तर्हि मंग इति भवति अत्र पश्यतु अत्र विशेषः अस्ति धातु सनुमस्ति नुमागमः अत्र अस्ति इजादि नास्ति परन्तु हलन्तमस्ति अत्र मंग इति हलन्तमस्ति इजादि नास्ति तर्हि सूत्रे इजादि इति लक्षणमस्ति इति कृत्वा किं भवति एषः धातुः इजादि नास्ति अर्थात् इ उ ऋ ए ओ ऐ औ एतेषु केनापि वर्णेन एतस्य आरम्भः नास्ति अत्र मकारेण आरम्भः एतस्य धातोः प्रथमवर्णः मकारः न इच्छ इत्युक्ते इच् प्रत्याहारः इ उ ऋ ए ओ ऐ औ तन्नास्ति तेन कारणेन आचार्यः इजादेः इति सूत्रे उक्तवान् इति कृत्वा अत्र मंग धातोः
नकारस्य कृत्प्रत्ययस्य नकारस्य नकारः न भवति इति एतत् प्रत्युदाहरणं। भवन्तः पश्यन्तु अत्र इदानीं पश्यतु अत्र किं रूपम् इति पश्यतु। प्र इति उपसर्गः, प्र इति उपसर्गः, तदनन्तरं मङ्गधातु, मङ्गधातोः अनीय प्रत्ययः। एतद् भवन्तः नोट् कर्तुं द्रष्टुं शक्नुवन्ति। प्रधातु, प्रधातोः पुनः प्र उपसर्गः, तदनन्तरं मङ्ग, तदनन्तरम् अनीय। तर्हि अत्र इजादि नास्ति, मङ्गधातु इजादि नास्ति। इजादि नास्ति इति कृत्वा तत्र नकारस्य नत्वं नास्ति। इजादि अस्ति चेत् नत्वं भवति, इजादि नास्ति चेत् नत्वं न भवति। तत्र प्रमङ्गनीयम् इति रूपं भवति, प्रमङ्गनीयम् इति रूपं। मङ्गधातु गमनार्थकधातु। यदा यदा अहं धातोः आरम्भं कृतवान् तदा कोऽपि नासीत्, ते जानन्तु। मगि सर्पणे इति धातु अस्ति, मगि सर्पणे इति धातु, मगि सर्पणे इति धातोः प्रमङ्गनीयम् इति रूपं भवति, प्रमङ्गनीयम् इति रूपं भवति। तत्र पश्यतु सूत्रे सनुमः इति उक्तमस्ति। सूत्रे किम् उक्तमस्ति? सनुमः इति उक्तमस्ति। भवन्तः द्रष्टुं शक्नुवन्ति। सनुमः नुमा सहितः इति। तत्र नुम् ग्रहणं किं सूचयति इत्युक्ते, नुम् ग्रहणं तत्र एवं सूचयति, नुम् ग्रहणम् अनुस्वार उपलक्षणम् इति अस्ति। नुम् ग्रहणम् अनुस्वारस्य उपलक्षणम् इति। अर्थात् यत्र नुमागमः भवति तदनन्तरं पुनः नुमागमः अनुस्वारः भवति। यथा एवम् अत्र अहं दर्शितवान्, पश्यतु। अत्र आदौ नुम् आगमः, तदनन्तरं नुमागमस्य अनुस्वारः, तदनन्तरम् अनुस्वारस्य परसवर्णः। अत्र स्टेप् त्रयं किं किमस्ति? प्रथमं नुम् इति आगमः 1, प्रथमं तु मग इति, तदनन्तरं नुमागमः म न ग, तदनन्तरं पुनः नकारस्य अनुस्वारः मङ्ग, तदनन्तरम् अत्र अनुस्वारस्य परसवर्णः मङ्ग इति। एतद् दर्शयितुं तत्र सूत्रे नुम् इति नुमाग तनुमः इति नुम् दत्तम्। अत्र नुम् अनुस्वारस्य उपलक्षणार्थम्, उपलक्षणं नाम तद् दर्शयितुम्। अर्थात् यत्र एतत् स्टेप् भवति तत्रैव नकारस्य नत्वं भवति, अन्यत्र न भवति। यत्र साक्षात् नकारः भवति चेत् न भवति। साक्षात् यदा धातौ नकारः अस्ति तर्हि न भवति। अत्र किं किं भवितव्यं? धातौ प्रथमं नुमागमः, तदनन्तरं तस्य अनुस्वारः, तदनन्तरं तस्य परसवर्णः। एवं भवति चेत् तत्र नकारस्य नत्वं भवति इति किञ्चित् कश्चन क्लिष्टः नियमः। परन्तु किमस्ति, यत् सर्वं वस्तुतः प्रयोगेण भवति, प्रयोगेण भवति। तत्र एतत् सन्दर्भे अहं किञ्चित् वक्तुम् इच्छामि। एकनिमिषः। केनापि तत्र ह्यः अस्माकम् एकं फीड्बैक् यदा वयं तत् स्वीकृतवन्तः, तत्र उक्तवन्तः भवान् अधिकम् उदाहरणानि प्रदर्शयतु इति। अहम् एकमेव उदाहरणम् अत्र अस्ति तदेव दर्शयित्वा इदानीं 10 दिनेभ्यः अस्माकं त्रयमेव सूत्रम् अग्रे गतमस्ति। तेन अहम् अधिकसूत्राणां यदि अहम् एकैकस्मिन् अधिक उदाहरणानि अहं वक्तुं प्रयत्नं करोमि चेत् एतत् वस्तुतः अस्मिन् वर्षेपि अस्माकं विषयः समाप्तः न भवति। परन्तु भवतां हस्ते यत् धातुपाठः अस्ति ततः किञ्चित् भवन्तः स्वयम् अध्ययनं कुर्वन्तु, पश्यन्तु इत्येव तस्य उत्तरं सर्वदा। अनन्तरं तस्य कृते अहं भवतां पठनाय 2-3 पुस्तकानां विवरणम् अहम् अनन्तरं गणे प्रेषयिष्यामि। तत्र इतोपि अन्य उदाहरणानि भवन्तः प्राप्नुवन्ति। तत्र कृतन्तदर्शिका इत्यादि पुस्तकानि सन्ति, अहं तस्य विवरणं करिष्यामि। तत्र एतादृश सर्वरूपाणि तत्र दत्तानि भवन्ति। अहं नियमान् पाठयामि। यदा नियमानां पाठनेन स्वयमपि वयं कर्तुं शक्नुमः। रेडिमेड् इति कष्टं भवति, कारणं प्रतिपदपाठः इति अहं सर्वदा वदामि। प्रतिपदपाठः एकैकं शब्दं स्वीकृत्य एकस्य सूत्रस्य कृते अहं 10 वा 15 उदाहरणानि करोमि। तत् प्रतिपदपाठः। प्रतिपदपाठः पाणिनिना न अङ्गीकृतः। पाणिनिना तु सामान्य उत्सर्गापवाद नियमेन पाठितवान्।
तर्हि स एव क्रमः अत्र कर्तुम् अहं शक्नोमि। किमर्थम् इत्युक्ते अन्यथा तु महान् कालः भवति तस्य पृष्ठतः। तावान् कालः न भवतेऽपि न ममापि न। तेन कारणेन तदर्थम् अहम् उपायान्तरं सूचयामि अनन्तरम्। इदानीं भवन्तः शान्त्या क्षमया एतत् शृणोतु। श्रुत्वा कश्चन संस्कारः भवति। तेन संस्कारेण वस्तुतः अस्माभिः अग्रे गन्तव्यं भवति। अग्रे गच्छामः। नुं ग्रहणम् अनुस्वार उपलक्षणार्थम् एषः नियमः अट्कुप्पाङ्गणं व्यवायेपि इति सूत्रेऽपि दत्तमस्ति। अट्कुप्पाङ्गणं व्यवायेपि इति सूत्रे अपि तत्र किमस्ति? तत्रापि एवं नुं ग्रहणम् अनुस्वारमेव दर्शयति। तेन इह न, तेन एकम् उदाहरणं तत्र दर्शयति। पश्यतु, अत्र एकम् उदाहरणमस्ति। प्रेन्वनम् इति एकः शब्दः। कः शब्दः? प्रेन्वनम् इति शब्दः। प्रेन्वनम् इति शब्दस्य कः अर्थः? प्रेन्वनम् इत्युक्ते तत्र कः धातुः इति प्रथमं वयं पश्यामः। प्रेन्वनम् इत्यत्र इन्व इन्व इति अस्ति। प्रपूर्वक इवि धातु, प्रपूर्वक इवि धातु, धातु अस्ति इवि इति धातु। भवन्तः कदाचित् अत्र एक विशिष्टं वैशिष्ट्यं नाम बहूनां नवीनानां धातूनाम् अस्माकं परिचयः भवति। इवि व्याप्तौ इति धातु अस्ति। कः धातु? इवि धातु व्याप्तौ इत्यर्थे अस्ति। इवि धातु व्याप्तौ अहं दर्शयामि भवते। अत्र इवि इति धातु अस्ति। इवि धातु व्याप्तौ इत्यर्थे इवि धातु भवति। इवि धातोः तत्र किं भवति? तत्र अन इति भवति। अन इति युवोरनाकौ इति अन इति प्रत्ययः भवति। इव धातु अन प्रा, भवन्तः द्रष्टुं शक्नुवन्ति। प्रा इवि अन। तर्हि इवि इति विषये अहं किञ्चित् इतोपि वदामि। इवि इति धातु, तदनन्तरं तत्र इवि इत्यस्य वकार, तत्र पश्यतु, इकारस्य इकारः इत् अस्ति। तर्हि इदित् अस्ति। नुमागमः भवति इ न व इति धातु भवति। इन्व इति भवति। इन्व इति भवति। तत्र पुनः प्र इति उपसर्गः, प्र इति उपसर्गः। प्र इन्व, तदनन्तरम् अन इति प्रत्ययः, कृत् प्रत्ययः। अन इति कृत् प्रत्ययः। इदानीं भवतां पुरतः किं किम् अस्ति? प्र इति उपसर्गः, इन्व इति धातु, तदनन्तरं पुनः अन इति प्रत्ययः। इन्व धातु इन्वति इति क्रियापदं भवति। इन्वति, इन्वति इत्युक्ते व्याप्नोति इत्यर्थः। व्याप्नोति इत्यर्थे इन्वति, इन्वतः, इन्वन्ति इति सिद्धरूपम् अस्ति। इन्वति, इन्वतः, इन्वन्ति इति भुवादिगण धातु। भुवादिगणे अस्ति, परस्मैपदी, सकर्मक धातु अस्ति, सेट् अस्ति, सेट् धातु अस्ति। इन्वति इति धातु, इन्वति इति क्रियापदं भवति। तर्हि अत्र पश्यतु, अत्र पश्यतु, अत्र किमस्ति? नुमागमः आगतः। नुमागमः आगतः चेदपि अत्र नुमागमस्य किं न भवति? अनुस्वारः न भवति। अत्र अनुस्वारः न भवति, परन्तु धातु नुं सहितः अस्ति। धातु नुं सहितः अस्ति, परन्तु धातोः किं नास्ति? अत्र अनुस्वारस्य ययि परसवर्णः इति अत्र अनुस्वारः न भवति। अनुस्वारः न भवति इति कृत्वा, अनुस्वारः इति न भवति इति कृत्वा तत्र किं भवति? तत्र परसवर्णः न भवति। तर्हि क्षम्यताम्, अत्र नश्चापदान्तस्य झलि इति सूत्रेण तत्र अनुस्वारः न भवति। नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारः न भवति इति कृत्वा तत्र न एव भवति, तत्र अनुस्वारः न भवति। सूत्रे नुम् अनुस्वार उपलक्षणार्थम् इति उक्तमस्ति।
सूत्रे यदि यत्र अनुस्वारः भवति, अनुस्वारः भूत्वा अनन्तरं परसवर्णः भवति, तत्रैव किं भवति? तत्रैव नकारस्य नकारः भवति। अत्र नकार नुमागमः अस्ति, परन्तु नुमागमः अग्रे न गच्छति, नुमागमः तत्रैव तिष्ठति। सः अनुस्वारः न भवति, अनन्तरं तस्य परसवर्णः अपि न भवति। ज्ञातं स्यात् भवन्तः, इदानीं भवता अवगतं स्यात्। पूर्वम् उदाहरणे वयं दृष्टवन्तः, मग्गिसर्पणे इत्यत्र तत्र नुमागमः आगतः, तदनन्तरम् अनुस्वारः आगतः। भवतां नोट् मध्ये पश्यतु, अनुस्वारः जातः, तदनन्तरं पुनः परसवर्णः जातः। अत्र किं जातम्? अत्र नुमागमपर्यन्तम् आगत्य स्थितम्, अग्रे न गच्छति। यदि अनुस्वारः न भवति, यत्र अनुस्वारः न भवति तत्र नकारस्य नत्वं न भवति। तदेव अनुस्वार उपलक्षणार्थम् इति। तत्र अत्र प्रक्रिया प्रेन्वनम् इत्येव भवति। प्रेन्वनम् इति रूपं न भवति, प्रेन्वनम् इत्येव तिष्ठति। प्रेन्वनम् इति नकारस्य नत्वं न भवति। तत्र कारणम्, अत्र नुमागमः अस्ति, तथापि किं नास्ति? तस्य अनुस्वारः वा परसवर्णः वा न। वयं मगिसर्पणे इत्यत्र वयं पश्यामः, अथवा मङ्घ इति पूर्वं दृष्टवन्तः मघि धातु, तत्र सर्वत्र किमस्ति? नकारः नुम, तदनन्तरं नेक्स्ट स्टेप अनुस्वारः, देन् नेक्स्ट स्टेप परसवर्णः। परन्तु अत्र स्टेप द्वयं नास्ति। तत्र किमस्ति? तत्र तावत् निमित्तं नास्ति। नश्च अपदान्तस्य झलि इति तत्र न प्रवर्तते। झल् प्रत्याहारे परे इति अस्ति, तन्नास्ति अत्र, तेन न भवति। सो प्रेन्वनम् इत्येव तत्र रूपं भवति, प्रेन्वनम् इत्येव रूपं भवति। तावदेव तस्मिन् विषये वक्तव्यमस्ति। किञ्चित् विषयः तु एवमस्ति, तेन कारणेन तत्र इतोपि तत्र सूत्रे एतावदेव तत्र विवरणमस्ति। पश्यतु भवन्तः, नुम् ग्रहणम् अनुस्वार उपलक्षणम्, नुम् ग्रहणम् अनुस्वारस्य उपलक्षणं। यत्र नुमागमः भवति तस्य नुमागमस्य अनुस्वारः भवति, यत्र अनुस्वारः भवति तदनन्तरं नकारस्य नत्वं भवति। अनुस्वारः यत्र न भवति तत्र नकारस्य नत्वं न भवति इति तस्य आशयः। एतद् अवगतं स्यात्। तदर्थमेव अक्कुप्पाङ्गणं व्यवायेपि इति सूत्रेपि एवं। तेन इह न, कुत्र न? प्रेन्वनम् इत्यत्र न। इह तु स्यादेव, इह तु स्यादेव। कुत्र? प्रोम्भणम् इति एकमस्ति, प्रोम्भणम् इत्यत्र तु भवति। प्रोम्भणम् इति तत्र उदाहरणमस्ति। प्रोम्भणम् इत्युक्ते तत्र किमस्ति? तत्र एवमस्ति, प्रापूर्वक उम्भ धातु अस्ति, प्रापूर्वक उम्भ धातु अस्ति। तत्र किमस्ति? उम्भ इति धातु। भवन्तः कदाचित् एतद् धातु अपि प्रथमवारं श्रुतवन्तः इति मन्ये। उम्भ इति धातु, उम्भ पूरणे इति धातु अस्ति, उम्भ पूरणे इति धातु। तत्र तुदादिगणे अस्ति एतद् धातु, तुदादिगण धातु। औं किं रूपं भवति तस्य? उम्भति इति रूपमस्ति। उम्भति, उम्भतः, उम्भन्ति इति क्रियापदम्। उम्भति, उम्भतः, उम्भन्ति। उम्भ धातु पूरणार्थे। जलम् उम्भति इत्युक्ते जलं पूरयति इत्यर्थः। पूरणार्थे उम्भति इति धातु। उम्भति, उन्भ इति अस्ति, उन्भ इति अस्ति। तत्र किमस्ति? तत्रापि मकारः अस्ति। तत्र प्र उपसर्गः उम्भ धातु, प्र उपसर्गः उम्भ धातु। तत्र यः मकारः अस्ति तत्र स्वाभाविकः अनुस्वारः अस्ति इति तत्र अस्ति। इह तु स्यादेव, इह तु स्यादेव। तत्र प्रोम्भति इत्यत्र तत्र स्वाभाविकरूपेण यः अनुस्वारः अस्ति, उन्भ, उन्भ इति नकारः, तस्य अनुस्वारः भूत्वा परसवर्णः।
तत्र पूर्वमेव धातौ एव उन्भ इति अस्ति धातु उ न भ किमस्ति उ धातु कथमस्ति एकवारं दर्शयामि उ न भ इति भवति धातु तत्र स्वाभाविकमेव तत्र किमस्ति स्वयमेव तत्र प्रपूर्वक धातोः आदौ एव धातौ एव तदस्ति इत्युक्ते तत्र इदानीं नकारः अस्ति तस्य अनुस्वारः भवति अनुस्वारः भूत्वा तदनन्तरं पुनः किं भवति परसवर्णः भवति उ न भ तदनन्तरं उ पुनः अनुस्वारः पुनः तत्र नकारस्य अनुस्वारः तदनन्तरं भ इति भवति तदनन्तरं थर्ड स्टेप मध्ये किं भवति उ धातु तदनन्तरं पुनः तस्य अनुस्वारस्य मकारः तदनन्तरं अकारः एवं भवति उम्भ प्रा उपसर्ग उम्भ प्रोम्भणम् इति रूपं भवति तर्हि तत्र अनुस्वारः अस्ति तत्र नुमागमस्य आवश्यकता नास्ति अनुस्वारः अस्ति कारणं तत्र नकारः पूर्वमेव अस्ति उन्भ धातु मध्ये तदनन्तरं नकारस्य अनुस्वारः भवति तर्हि अनुस्वारः भवति तस्य पुनः परसवर्णः भवति तर्हि तो तत्र अनुस्वारः अस्ति तर्हि नुम नास्ति चेदपि चलति अनुस्वारः अस्ति चेत् पर्याप्तं कारणं नुमिति सूत्रे अनुस्वार उपलक्षणार्थम् अनुस्वारं दर्शयितुं सूत्रे नुं ग्रहणं कृतम् अर्थात् साक्षात् नुम् आगन्तव्यं नास्ति स्वयमेव तत्र धातौ भवति चेदपि चलति तत्र नकारः अस्ति उ न भ तदनन्तरं तत्र अनुस्वारः तदनन्तरं मकारः तर्हि उम्भ इत्यत्र नकारस्य नत्वं भवति इति सामान्येन भवन्तः अवगच्छन्तु इतोपि कालान्तरे इतोपि यदि इतोपि स्पष्टता कालान्तरे भवति अन्येषां सूत्राणाम् अभ्यासेन प्रयोगेण संस्कारेण भवति यदि अस्मिन् विषये कस्यापि संशयः अस्ति तर्हि भवन्तः माम् अस्माकं सब कम्युनिकेशन् कृते भिन्न भिन्न प्रकाराः सन्ति तत्र भवन्तः मया सह सम्पर्कं कर्तुं शक्नुवन्ति यदा वाट्सप् द्वारा वा अथवा सन्देशद्वारा वा येन केनापि प्रकारेण तर्हि अहम् इदानीम् अग्रिमं सूत्रं प्रति गच्छामि एषः विषयः एतस्य सूत्रस्य पूर्णविवरणम् अत्र समाप्तम् इदानीम् अग्रिमं सूत्रम् अस्ति इतोपि सूत्रद्वयम् अस्ति नकारस्य नत्वविषयक नियमः इतोपि सूत्रद्वयानन्तरं पुनः वयम् अस्माकं कृत्यप्रकरणं प्रति पुनरागच्छामः पश्यतु अत्र वा निंस निंक्ष निन्दाम् इति अग्रिमं सूत्रम् किं सूत्रमस्ति वा निंस निंक्ष निन्दाम् इति सूत्रम् वा निंस निंक्ष निन्दाम् इति सूत्रं वयं पश्यामः तत्र सूत्रसङ्ख्या अस्ति 2 एकनिमेषः अत्र तत्र वयम् अन्यविषयान् अत्र पश्यामः वा निंक्ष निन्दा निंस निंक्ष निन्दाम् इति सूत्रं तत्र पश्यतु वा इति अव्ययम् निंस निक्ष निन्दाम् इति षष्ठी बहुवचनम् निंसश्च निक्षश्च निन्दच इति त्रयाणां शब्दानां तत्र द्वन्द्वसमासः इतरेतरयोगद्वन्द्वः इति उच्यते किं किमस्ति निंसः च निक्षश्च निन्दच इति तत्र तेषां समासः तेषाम् इतरेतरयोगद्वन्द्वः तत्र निंस निक्ष निन्दा तेषामिति षष्ठी बहुवचनम् अनुवर्ति अस्ति केषां शब्दानाम् अनुवृत्ति अस्ति उपसर्गात् बहुलम् इति पूर्ववत् अनुवृत्ति कृत्यचः इति सूत्रात् कृति इति अनुवृत्ति रसाभ्यां नोण समानपदे इति सूत्रात् रसाभ्याम् इति अनुवृत्ति
इति त्रयाणां शब्दानाम् अत्र अनुवृत्ति अस्ति। किं किम् अस्ति? उपसर्गात् कृति अनन्तरं रसाभ्यां सूत्रस्य पूर्णतायै पूर्वत्र सिद्धं संहितायाम् इति अधिकारः। तत्र सूत्रार्थः एवमस्ति। निंस निक्ष निन्द इत्येतेषां नकारस्य उपसर्गात् निमित्तात् उत्तरस्य वा नकारादेशः भवति। अत्र विकल्पेन नकारः विधीयते त्रयाणां धातूनां। केषां केषां धातूनां प्रयोगे? निंस निक्ष निन्द इति त्रयाणां धातूनां प्रयोगे नकारस्य कृत्प्रत्ययस्थ नकारस्य विकल्पेन नकारः भवति। तत्र रूपद्वयं भवति। किं किं भवति? तत्र नकाररूपमपि भवति, नकाररूपमपि भवति। केषां केषां धातूनां? प्रणिंस निंस निक्ष निन्द इति त्रयाणां धातूनां प्रयोगे तथा भवति। तत्र पश्यामः वयं सूत्रार्थः स्पष्टः। मनोरमाय सिद्धान्तकौमुद्यामपि तत्र अधिक एतत् नास्ति। पश्यतु, येषां येषाम् इत्युक्ते येषां त्रयाणां धातूनां। केषां केषां धातूनां? निंस निक्ष निन्द इति धातुत्रयम्। एतेषां त्रयाणां धातूनां प्रयोगे उपसर्गस्तात् निमित्तात् परस्य एतेषां त्रयाणां धातूनां प्रयोगे कृत्प्रत्ययस्थस्य नकारस्य नत्वं विकल्पेन भवति। विकल्पेन भवति इत्यर्थः। कृत्प्रत्ययस्थस्य क्षम्यतां तथा नास्ति। कृत्प्रत्यये परे धातोः नकारस्य नत्वं विधीयते। धातोः नकारस्य नत्वं विधीयते। कृत्प्रत्ययस्थ नास्ति। येषां नकारस्य नो वा स्यात् कृतिपरे इति। अर्थात् येषां धातूनां नकारस्य नत्वं भवति विकल्पेन। कृत्प्रत्ययस्थ नास्ति। धातूनाम् अहम् उदाहरणम् अत्र दर्शयामि। प्रथमं धातोः विवरणं करिष्यामि, तदनन्तरं पुनः तत्र वयम् उदाहरणार्थं गच्छामः। तत्र प्रथम धातुः अस्ति निम्स इति धातुः अस्ति। किं धातुः अस्ति? निम् इति धातु। तत्र तस्य निम्स इति धातुः भवति। तत्र निम्स चुम्बने इति अस्ति। निम्स धातु तत्र निसि चुम्बने इति धातुः अस्ति। चुम्बनार्थक धातुः अस्ति। निसि चुम्बने इति आत्मनेपद धातु। निसि चुम्बने इति धातु। तत्र वस्तुतः निसि चुम्बने इति मूलधातुः अस्ति चेदपि तस्य प्रयोगे तु निम् इति भवति। नकारस्य नत्वं भवति। निम्स् इति भवति। अहं दर्शयामि कथं भवति धातु। तत्र निम्स इति भवति। प्रयोगदशायां धातु किं भवति? निम्स इति धातु। मूलधातुः अस्ति निसि। एवं भवति धातु। निम्स इति भवति। तत्र निम्स धातु निम्स धातोः अर्थः चुम्बनार्थकः अर्थः। तत्र निम्स धातोः अर्थः निम्स इति भवति। पश्य, एवं धातुः भवति। तत्र पूर्वं तत्र उपसर्गस्थ निमित्तं प्र इति भवति। प्र इति उपसर्गः। तदनन्तरं तत्र इडागमः भवति। सेट् अस्ति, इडागमसहितमस्ति, सेट् अस्ति। तर्हि प्र निम्स इ तदनन्तरं तव्य तव्यप्रत्ययः। तव्य अनियर इति तव्यप्रत्ययः। पश्यतु, भवतां पुरतः इदानीं पूर्णप्रक्रिया दृश्यते। प्राधातु प्राधातोः प्र उपसर्गः निम्स धातु। तदनन्तरम् इट् आगमः आर्धधातुकस्य इड्वलादेः इति इट् आगमः तव्यप्रत्ययः। तर्हि अत्र किम् उक्तम् इत्युक्ते अत्र एषः नकारः अस्ति खलु। अत्र कृत्प्रत्ययः परे अस्ति। तव्य इति कृत्प्रत्ययः परे अस्ति। तव्य इति कृत्प्रत्यये परे निम्स इति धातोः नकारस्य किं भवति? निम्स इति धातोः नकारस्य विकल्पेन नकारः भवति। विकल्पेन नकारः भवति।
विकल्पेन नकारः भवति चेत् कथं भवति रूपं तत्र पश्यामः वयं प्रा इति एकं तदनन्तरं नि इति भवति नि इति भवति तदनन्तरं पुनः अनुस्वारः भवति नि इति भवति तदनन्तरं पुनः अनुस्वारः क्षम्यतां प्रणिंस इति भवति नि अनन्तरम् अनुस्वारः राइट अनुस्वारः किञ्चित् दूरे तिष्ठतु चिन्ता नास्ति तदनन्तरं स अनन्तरम् इ तदनन्तरं तव्य तव्य पश्य एवं भवति तत्र किं भवति प्रनिंसतव्य इति नकारस्य स्थाने नकारादेशः भवति विकल्पेन तर्हि रूपद्वयं भवति कीदृशं रूपद्वयं भवति एकं तु प्रनिंसितव्य इत्यपि रूपं भवति अपरं रूपं तु प्रणिंसितव्य इत्यपि रूपं भवति इति रूपद्वयं भवतां कौमुदी मध्ये दत्तमस्ति भवन्तः द्रष्टुं शक्नुवन्ति भवन्तः पश्यन्तु अत्र पश्यतु प्रणिंसनं उदाहरणं तत्र भिन्नं भिन्नम् अस्ति अस्मिन् पुस्तके तु प्रणिंसितव्यम् इति काशिकायाम् अत्र तु पश्यतु भवतः प्रणिंसितव्यम् इति अस्ति मनोरमा सिद्धान्तकौमुदी प्रणिंसितव्यम् एकं रूपं प्रणिंसितव्यम् धातोः नकारस्य नत्वं भवति धातोः नकारस्य विकल्पेन नत्वं भवति अत्र धातोः नकारस्य विकल्पेन नत्वं विधीयते अत्र एतत् स्पष्टं स्यात् एतत् अधिक कॉम्प्लिकेशन्स् अत्र न सन्ति स्पष्टमस्ति निंसधातु निक्षधातु तदनन्तरं निन्दधातु अत्र यः नकारः भवति एतस्य नकारस्य स्थाने किं भवति एतस्य नकारस्य स्थाने नकारः विकल्पेन तत्र पश्यतु प्रणिंसितव्यम् इति रूपद्वयम् अन्येषां धातूनां विषयेपि विवरणं करिष्यामि तत्र द्वितीय धातु अस्ति तत्र किमस्ति निक्षधातु अस्ति केवलम् एकमेव उदाहरणं तत्र दत्तम् अन्यत् समानमेव द्रष्टव्यं परन्तु अहं केवलं भवताम् अवगमनाय तत्र एतद् विवरणं वदामि धातु अस्ति निक्षधातु निक्षचुम्बने चुम्बनार्थक धातु अस्ति निक्षति इति प्रयोगः चुम्बते इत्यर्थे निक्षति इति प्रयोगः निक्षति निक्षतः निक्षन्ति इति क्रियापदम् निक्षति निक्षतः निक्षन्ति इति भुवादिगण धातु अस्ति परस्मैपदी अस्ति सकर्मक धातु अस्ति सेट् अस्ति निसि इव अत्रापि समानार्थः निक्ष प्रयोगे तु निक्ष इति दृश्यते तर्हि तस्य किं रूपं भवति प्रणिक्षितव्यम् इत्यपि रूपं भवति पुनः प्रणिक्षितव्यम् इत्यपि रूपं भवति तदनन्तरं प्रनिक्षितव्यम् इत्यपि रूपं भवति रूपद्वयं भवति तदुदाहरणम् अत्र दत्तं नास्ति तद् अस्माभिः ज्ञातव्यं प्रनिक्षितव्यं भवन्तः नोट् कृत्वा स्थापयन्तु तृतीय धातु अस्ति निन्दधातु तत्र इतोपि एकः धातु अस्ति निन्दधातु निन्द इति धातु भवति निन्दधातोः लक्षणमस्ति तत्र निन्दधातु कुत्सार्थे अस्ति मूलतः धातु अस्ति भवन्तः तत्र मूलधातु अस्ति कः एकवारं दर्शयामि मूलधातु अस्ति निधि इति धातु अस्ति निधि धातु एवमस्ति मूलधातु निधि इति धातु अस्ति तस्मात् निधि इति धातोः निष्पन्नः अस्ति निन्द इति प्रक्रियादशायाम् एषः धातु किं भवति निन्द इति भवति कदाचित् एवं समस्या भवन्ति भवन्ते कारणं भवन्तः निन्द इति धातु अन्विषति कुत्रचित् न दृश्यते कुत्रचित् निधि इत्येव दृश्यते अर्थात् मूलतः धातु अस्ति निधि कुत्सायाम् एतत् द्रष्टव्यम् एतत् बहु रहस्यम् एतत् सर्वं भाषायाः रहस्यं भवति यदा मूलतः धातु निधि अस्ति परन्तु यदा नुमागमः भवति कारणं तत्र इकारः इत् अस्ति नुमागमः भवति अनन्तरं सर्वदा
धातोः आदौ यः नकारः भवति प्रयोगे तु नकारः भवति धातोः आदे नकारः भवति निद इति निन्द इति भवति रूपं निन्द कुत्सायां भवन्तः जानन्ति शब्दं तु जानन्ति निन्दति निन्दतः निन्दन्ति इति भुवादि प्रकरणे अस्ति निन्दति निन्दतः निन्दन्ति इति सकर्मकः सेट् धातुः अस्ति निन्दति निन्दतः निन्दन्ति निन्दसि निन्दतः निन्दतः तर्हि अत्र निन्दधातु तत्र प्रयोगः अस्ति प्रणिन्दितव्यम् इति अस्ति पश्यतु अत्र प्र इति तत्र उपसर्गः निन्दधातु इडागमः तव्यप्रत्ययः प्रनिन्दितव्य इति एकं रूपं भवति अनेन सूत्रेण नकारस्य णत् भवति चेत् किं रूपं भवति प्रनिन्दितव्य इत्यपि रूपं भवति उभयदापि रूपं भवति अत्र नि इत्यस्य स्थाने एकं रूपं किं भवति नि एवमपि रूपं भवति प्रणिन्दितव्यम् इत्यपि रूपं भवति अर्थात् रूपद्वयं प्रनिन्दितव्यम् इत्यपि भवति प्रनिन्दितव्यम् इत्यपि रूपं भवति इति एषः विषयः तावदेव तत्र अस्ति तावदेव अत्र सरलं सूत्रं सूत्रस्य विवरणं पुनः एकवारम् अग्रे पश्यामः वा निंस निक्ष निन्दाम् इति सूत्रम् येषाम् इत्युक्ते निंस निंक्ष निन्द इति धातूनां नस्य नः वा स्यात् अर्थात् एषः धातु तत्र यः नकारः अत्र नकारः अत्र नकारः अत्र नकारः एतेषां त्रयाणामपि नकाराणां किं भवति नत्वं भवति निंसधातोः निंशधातोः निन्दधातोः नकारस्य नकारः विकल्पेन भवति कदा कृतिपरे कृतिपरे इत्युक्ते कृत्प्रत्यये परे इत्यर्थः कृत्प्रत्ययः अत्र अस्ति तव्य तव्य इति कृत्प्रत्ययः तत्र कृतिप्रत्यये परे इति उक्तम् एतावदेव तत्र एतस्मिन् विषये वक्तव्यम् अत्यन्त सरलः नियमः उदाहरणानि अपि मया प्रतिपादितानि अग्रिमं सूत्रं किञ्चित् एवमस्ति तत्र कातिचन अधिकधातवः दर्शिताः एकस्मिन् एव सूत्रे तत्र वयं पश्यामः तत्र सूत्रमस्ति एकवारं सूत्रम् अत्रैव दर्शयामि तदनन्तरम् अग्रे गच्छामः न तत्र किमस्ति सूत्रं पश्यतु न भा भू पू कमि गमि प्यायि वेपाम् इति सूत्रमस्ति तत्र किमस्ति एतस्य उच्चारणमपि मनोहरमस्ति सुन्दरमस्ति इति अस्ति अर्थात् एवं तत्र एतस्य धातोः उच्चारणं तत्र श्रुतम् अस्माभिः अत्र न इति अव्ययम् तदनन्तरं पुनः अत्र के भा भू पू कमि गमि प्यायि वेपाम् इति तत्र अस्ति षष्ठी बहुवचनमस्ति के धातवः सन्ति तत्र धातवः सन्ति भा धातु भू धातु तदनन्तरं पू तदनन्तरं कम तदनन्तरं गम तदनन्तरं प्याय तदनन्तरं किमस्ति तत्र धातुः अस्ति वेप इति एतेषां धातूनां तत्र अनुवृत्ति पश्यामः वयम् उपसर्गात् इति अनुवर्तते उपसर्गात् बहुलम् इति उपसर्गात् इति अनुवर्तते कृत्यचः इति कृति इति अनुवर्तते रसाभ्याम् इति तत्र रसाभ्यां नोण समानपदे इति सूत्रात् रसाभ्याम् इति अनुवर्तते पूर्वत्र सिद्धं संहितायाम् इति अधिकारः अत्र एवमस्ति अत्र वयं पश्यामः एभ्यः परस्य एभ्यः इत्युक्ते एतेभ्यः धातुभ्यः परस्य कृन्नस्य इत्युक्ते कृत्प्रत्यये वर्तमानस्य नकारस्य नकारः न भवति अर्थात् अत्र सर्वत्र कृत्यचः इति सूत्रेण
नकारस्य णत्वं भवितुम् अर्हति। यदा निषेधः क्रियते, अत्र निषेधः कदा क्रियते? यत्र प्रवृत्ति भवति तत्रैव निषेधः भवति। यदि भवतः गृहे कोऽपि अन्तः आगच्छति चेदेव भवन्तः मा आगच्छतु इति वदति खलु। यदि कोऽपि न आगच्छति तर्हि वयं वृथा स्थित्वा न वदामः मा आगच्छतु इति। यदा कोऽपि आगच्छति तदा निषेधः भवति। अत्र सर्वत्र नकारस्य णत्वं भवितुम् अर्हति। अत्र सर्वत्र कृत्प्रत्ययस्य नकारस्य णत्वं भवितुम् अर्हति। केन सूत्रेण भवितुम् अर्हति? कृत्यचः इति वयं पूर्वं दृष्टवन्तः। तेन सूत्रेण भवितुम् अर्हति। परन्तु तस्य णत्वस्य निषेधः क्रियते अत्र। तदेव येभ्यः कृन्नस्य नः न इति उक्तं। कृन्नस्य नः न इति उक्तं। तदेव अत्र पश्यतु। भा भू पू कामि गमि प्यायि वेप इत्येतेषाम् उपसर्गस्तात् निमित्तात् उत्तरस्य कृस्तस्य नकारस्य नकारादेशः न भवति इति एतस्य सूत्रार्थः। एतत् सूत्रार्थं काशिका सूत्रार्थम् इतोपि स्पष्टमस्ति। काशिकायाः सूत्रार्थः मनोरमा अपेक्षा कौमुदी अपेक्षया अत्र किञ्चित् विशदया रीत्या सूत्रार्थः दत्तः। भवन्तः तद् नोट् कर्तुं शक्नोति। कारणं कौमुदी मध्ये अत्यन्त सरलया रीत्या अस्ति। पश्यतु, येभ्यः कृन्नस्य णुः न इत्येव अस्ति। अत्यन्त लघु शब्द अल्पैः शब्दैः। परन्तु काशिकाकारः किञ्चित् उत्तमं विवरणं कृतवान् अस्ति अत्र। एतत् भवन्तः अहं पश्यामि अत्र काशिका अर्थः योग्यः। किं? भा भू पू कमि गमि प्यायि वेप इत्येतेषाम् उपसर्गस्तात् निमित्तात् उत्तरस्य कृस्तस्य नकारस्य नकारादेशः न भवति इति निषेधः। न भवति इति निषेधः। तर्हि तत्र न भवति इति किमर्थं निषेधः? कृत्यचः इति सूत्रेण अत्र नकारः भवितुम् अर्हति। तर्हि तस्य अत्र निषेधः क्रियते इत्यर्थः। तत्र सामान्य सूत्रार्थः एवमेव अस्ति। तर्हि अस्माभिः तत्र किं करणीयं भवति? तत्र इदानीं अग्रे तत्र तस्य प्रक्रियां वयम् एकवारं पश्यामः। इतोपि तत्र अहं दर्शयामि भवन्तं। तत्र प्रथमम् उदाहरणमस्ति किमस्ति? भा धातु। भा धातोः तत्र उदाहरणमस्ति प्रभानम् इति उदाहरणमस्ति। प्रभानम् इति उदाहरणम् अत्र दृश्यते। मनोरमायां किमस्ति इति पश्यामः। मनोरमायां प्रभानीयम् इति उदाहरणं। वयं मनोरमाम् आश्रित्य अग्रे गच्छामः। प्रभानीयम् इति भवति। प्र धातु धातु अस्ति भा। भा धातु अस्ति। भा धातु दीप्तौ इत्यर्थे अदादिगणस्य धातु। भा दीप्तौ इति धातु। भा दीप्तौ इति धातु भवति। धातूनां किञ्चित् भवन्तः नोटिंग कृत्वा स्थापयन्ति, भवते अग्रे लाभाय भवति। भा धातु, प्रा धातु, प्रा धातोः अनन्तरं तस्य पूर्वम् उपसर्गः अस्ति। अनेन भा धातु भाति। भाति इति भवन्तः जानन्ति। भाति भातः भान्ति इति भवति। भा दीप्तौ अदादिगणपठितधातुः अकर्मकधातुः भा धातु। भा धातोः किं भवति? अनीयर् प्रत्ययः। प्रभा अनीय इति भवति। प्रभा अनीय इति भवति चेत् अत्र किं भवति? अत्र एतद् मिलित्वा प्रभानीय इति भवति। प्रभानीय इति भवति। प्रभानीय इत्यत्र भवन्तः पश्यन्तु। प्रभानीय इत्यत्र उपसर्गे रेफः अस्ति, भा धातु अस्ति, तदनन्तरं कृत् प्रत्ययः तत्र अनीय इति अस्ति, तत्र नकारः अस्ति,
सः नकारः अचः परः अस्ति। तर्हि कृत्यचः इति सूत्रेण अत्र नकारस्य स्थाने किं भवितुम् अर्हति? अत्र नकारस्य स्थाने नकारः भवितुम् अर्हति। केन सूत्रेण? कृत्यचः इति सूत्रेण किं भवितुम् अर्हति? नकारः भवितुम् अर्हति। कस्य स्थाने? एतस्य नकारस्य स्थाने। नकारस्य स्थाने नकारः भवितुम् अर्हति। तस्य नकारस्य अनेन सूत्रेण निषेधः क्रियते। निषेधः क्रियते अर्थात् अयं नकारः अत्र न भवति इति निषेधः क्रियते अनेन सूत्रेण। किं सूत्रं? सूत्रं पठामः। सूत्रमस्ति, भवन्तः पठितवन्तः पूर्वम्। एतावत् पश्यतु। न भा भू तत्र एकैकधातोः अपि विषये एवमस्ति। भा धातोः, भू धातोः, पू कमि गमि प्यायि वेप एतेभ्यः सर्वेभ्यः धातुभ्यः परस्य कृत्प्रत्ययस्तस्य नकारस्य नत्वं न भवति इति तत्र एकैकं तत्र उच्यते। तत्र एकधातु प्रभानीयम् इति अभवत्। तर्हि द्वितीय धातु अस्ति, तत्र पुनः अपरधातु अस्ति। अत्र किमस्ति? द्वितीय धातु किमस्ति? भू धातु अस्ति खलु। अपरधातु द्वितीय धातु कः अस्ति? भू इति धातु अस्ति। भू इति धातु अस्ति। तत्र भू धातु भवन्तः जानन्ति। भू धातु इति तत्र स्पष्टं, तत्र मया अधिकविवरणं करणीयं नास्ति। भू धातु भवन्तः जानन्ति। उकारस्य गुणः भवति प्र, उकारस्य गुणः भवति चेत् प्र भो इति भवति, एतदपि जानन्ति। प्रो भो ओकारस्य पुनः अवादेशः भवति। अवादेशः भवति चेत् प्रभव अनीय इति भवति। मिलित्वा किं भवति? प्रभवनीयम् इति रूपं भवति। प्रभवनीयम् इति रूपं भवति। तत्र एवं भवति। प्रभवनीय इति प्रातिपदिकं, राइट? प्रभवनीय इति प्रातिपदिकमस्ति। प्रभवनीय इति द्वितीयं प्रातिपदिकं। तत्र किं भवति? तत्रापि एवमेव पश्यतु। भूधातु, तदनन्तरम् उपसर्गः, तदनन्तरम् उपसर्गे रेफः, तदनन्तरं कृत् नकारः, अकारः अकारः पूर्वमस्ति। तर्हि अत्रापि नकारस्य स्थाने किं भवितुम् अर्हति? नकारः भवितुम् अर्हति। अत्रापि केन सूत्रेण? कृत्यचः। कृत्यचः इति सूत्रेण, कृत्यचः इति सूत्रेण नकारः भवितुम् अर्हति। तस्य नकारस्य अनेन सूत्रेण निषेधः क्रियते। तर्हि किं रूपं भवति? प्रभवनीयम् इत्येव रूपं भवति। अस्माकं संशयः भवति, एतद् इदानीं संशयः, यत्र कुत्रापि तादृशप्रयोगः, अरे किमर्थं प्रभवनीय इति नास्ति? अन्यत्र सर्वत्र भवन्तः कृत्यचः इति प्रभवनीयं प्रकोपनीयम् इत्यादिकम् उक्तं खलु, पुनः किमर्थम् अत्र नास्ति इति अस्य नियमः प्रभवनीयम् इति तत्र नियमः कृतः अस्ति। तर्हि एषः प्रभवनीय इति उदाहरणं। तत्र भवन्तः अन्य सर्वं जानन्ति, सुप्रत्ययः आदेशः पूर्वरूपः इति। प्रभवनीयम् इति भवति। तत्र पुनः प्रभवनीयम् इति रूपं भवति। तत्र अपरम् अग्रिमम् उदाहरणमस्ति। अग्रिमम् उदाहरणं तत्र दत्तमस्ति। तत्र एकवार्तिकमस्ति। किमर्थम् इत्युक्ते तत्र सूत्रे पू इति दत्तमस्ति। सूत्रे किमस्ति? पू इति दत्तमस्ति। तर्हि पू इति दत्तमस्ति चेत् तत्र समस्या का इत्युक्ते एकः संशयः भवति। तत्र एकः विषयः, एकः संशयः किमस्ति इत्युक्ते पश्यतु, पू इति अस्ति। पू इत्यस्मात् किं किं भवितुम् अर्हति इत्युक्ते तत्र पूञ्य, पू इत्यस्मात् तत्र पूञ्य इति एकः धातुः अस्ति। तद्विहाय इतोपि एकः धातुः अस्ति पू। तत्र एकः धातुः अस्ति पूङ् इति एकः धातुः अस्ति। पश्यतु, इदानीं संशयः जातः। आचार्यः
पू इत्युक्ते पूञ्यधातुः वा पूङ्-धातुः वा इति प्रश्नः। सूत्रे तु किमस्ति? सूत्रे तु केवलं भू पू इति एव अस्ति। सूत्रे तु केवलं पू इत्येव अस्ति। सूत्रे भवन्तः पश्यन्तु, केवलं किमस्ति? पू, भा, भू, पू इति अस्ति। तर्हि पू इत्यनेन पूञ्यधातुः वा पूङ्-धातुः वा? धातुद्वयमस्ति। पूञ् इत्यपि धातुः अस्ति, पुङ् इति धातुः अस्ति। तर्हि तदर्थं वार्तिकं किमस्ति? पूञ्य एव इह ग्रहणमिष्यते। तत्र वार्तिककारः वदति, वार्तिककारः किं वदति तत्र पश्यतु, पूञ्य एव इह ग्रहणम् इष्यते। अत्र पुङ् नास्ति, पूञ् अस्ति। पूङ् धातुः नास्ति, कस्य धातोः ग्रहणमस्ति? पूञ्य इति धातोः ग्रहणमस्ति। पूञ्य धातोः ग्रहणमस्ति इति आचार्यः तत्र प्रतिपादयति। पूञ्यपवने इति धातु, पूञ्यपवने इति धातुः अस्ति। पूञ्यधातु क्रियादिगणे भवति, पूञ्यधातु। पूञ्यपवने इति पुनाति इति रूपमस्ति। भवन्तः जानन्ति, पुनाति, पुनीतः, पुनन्ति इति तत्र धातुः भवति, पुनादि। परन्तु तर्हि भवतां कदाचित् केषाञ्चन जनानां, केषाञ्चन मम छात्राणां कदाचित् संशयः भवति, महोदय तर्हि पूङ् इत्युक्ते किं भवति इति। पूङ् इत्यपि पवने एव अर्थः अस्ति, परन्तु धातोः पूङ् धातु भुवादिगणे अस्ति, पूञ्य धातु क्रियादिगणे अस्ति। अत्र पवते इति रूपं भवति, तत्र पुनाति इति रूपं भवति। अर्थे भेदः नास्ति, अर्थे भेदः नास्ति। पूङ् धातोः किं रूपं भवति? पवते इति रूपं भवति। पवते, पवते, पवेते, पवन्ते। पूञ्य धातोः क्रियादिगणे अस्ति इति कृत्वा पुनाति, पुनितः, पुनन्ति इति रूपं भवति। अर्थः सम्यक् समानमेव अर्थः अस्ति, अर्थे भेदः नास्ति। तर्हि पूञ्य धातु, पूङ् धातु इति धातुद्वयं। पूञ्य धातु कुत्र अस्ति? क्रियादिगणे। पूङ् धातु भुवादिगणे भवति, भुवादिगणे भवति। तर्हि अत्र पूञ्य धातोः ग्रहणम् अत्र करणीयम् इति आचार्यः वदति। पूङ्स्तु किं भवति? पूञ्य धातु भवति चेत् किं भवति? प्रवपनीयम् इति रूपं भवति इति अग्रे वयं पश्यामः तस्मिन् विषये। इदानीम् एतत् सूत्रं समाप्तं नास्ति, अहम् अग्रिमे वर्गे एतं सूत्रं समापयामः। इदानीं वयम् अत्र तिष्ठामः। इदानीम् अग्रिमः वर्गः अस्माकं भवति सोमवासरे प्रातःकाले। सोमवासरे प्रातःकाले 6:30 केनापि एकनिमेषम् अहं स्वीकरोमि। समयपरिवर्तनविषये किमपि एका सूचना आगता, समयपरिवर्तनम् इत्यादिकं न शक्यते। अहम् एतत् समयमेव, एतस्मात् विहाय मम वस्तुतः समयः नास्ति। अहम् एतत् किमस्ति तत्र अन्यसमये तु मम उपलब्धिरेव न भवति। अहं तु कार्यालये न बहु व्यस्तः भवामि, तेन तद् सम्भाव्यमस्ति, क्षम्यताम्। श्वः प्रातःकाले 6:30 येषां सन्धिविषये ज्ञानम् आवश्यकं, यदि किञ्चित् भवन्तः अधिकं ज्ञातुम् इच्छन्ति तर्हि अहं गतसप्ताहेपि उक्तवान्, मम सन्धिविषयकः वर्गः अपि चलति। प्रातःकाले 6:30तः 6:30पर्यन्तम् अहं सन्धिविषये प्राथमिकान् अंशान् पाठयामि, वर्णान् आरभ्य, अक्षराणि आरभ्य। तस्य इदानीं तृतीयः वर्गः श्वः भवति। भवन्तः यदि इच्छन्ति आगन्तुं शक्नुवन्ति। अत्र गणे अहं तस्य लिङ्क् स्थापयामि, जूम् एप्लिकेशन् मध्ये एव अस्ति। केचन गतसप्ताहे आगतवन्तः। तेन किं भवति, तेन लाभः कः इत्युक्ते अच्, अट्, अल्, इल् इत्यादि यत्समये प्रत्याहारादीनां विषये सर्वं तत्र विवरणं भवति। तावदेव अद्य वक्तव्यमस्ति। इदानीं वयम् अत्र शान्तिमन्त्रेण सह अस्य सप्ताहस्य वर्गं समापयामः। इदानीं पर्यन्तम् अस्माकं 10 वर्गाः समाप्ताः। भवतां एतावत्पर्यन्तं भवतां पेशियन्स् कृते अहम् अनुमोदनं करोमि। कारणं सामान्यतः व्याकरण अध्ययने एषा महती समस्या भवति। सामान्यतः शीघ्रमेव पेशियन्स् नष्टं भवति।
आदौ एव जनाः दिनद्वयं श्रुत्वा वदन्ति चिन्तयन्ति एतत् बहु कष्टं भवति इति तेन तथा पेशेन्स् भवन्तः स्थापितवन्तः इति महान् आनन्दः